स्वस्ति न इन्द्रो वृद्धशर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पायः पृथिव्यां पाय ओषधीषु पायो दिवान्तरिक्षे पायो धाः पायस्वतिः प्रदिशः शान्तुमयं विष्णोरराटमसि विष्णोः सन्पत्रेस्थो विष्णोः स्युरसि विष्णोर्दुर्वो असि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्ने आसुव एतन्ते देव सवितुर्जजं प्राहुर्बृहस्पतये ब्रह्मणे तेन जजमवतेन जजपति तेन मामव मनो ज्योतिर्दुःखदामाजस्य बृहस्पतिर्जजमिमन्तनोत वृषं जजगुं समिमन्दधातु विश्वे देवास इह मादयन्तमो प्रतीक्षा एक वै प्रतिष्ठा नाम जजो यत्रैषेण जजेन जजन्ति सर्वमेव प्रतिष्ठितं भवति गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो ममे आहम जानि गर्भधमा त्वं जासि गर्भधम् नमो गणेभ्यो गणपतिवत्सवो नमो नमो व्रातेभ्यो व्रातपतिवत्सवो नमो नमो वृक्षेभ्यो वृक्षपतिवत्सवो नमो नमो विरूपेभ्यो विश्वरूपे वत्सवो नमो नमः अम्बे अम्बिके अम्बालिके नमः नयति कश्चन सुभद्रिकां काम्बिल्लवासिनीं स्वस्ति श्रीमन्महागणाधिपतये नमः।